ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी कुरु गंगा प्रवास एतानि पुण्यतीर्थानि एव देवस्नानकल्पं विष्णोर्विष्णोर्विष्णु अद्य पुण्यानि आस्मिन् कृष्णतृतीयं रेवती मीनराशिके श्रीचन्द्रमसि शुक्रे च कन्यायं च रविग्रहे यमजग्नितपोस्थल्यं नर्मदा दक्षिणतटे गौतमगोत्रधर्मेण दुर्गाप्रसादनामतः करिष्येऽहमभिषेकं च तर्पणं च भक्तितः कानकेशबुधेशाभ्यां पितृतृप्ताय चिन्तनम्। डम्बुरुधररूपे शानीश्वरस्य सत्स्थली गोलन्थ्राग्रामनाम्नेयं पितृमातृसुतात्मिकी रन्धाग्रामे च गणेश पूर्वे च सिद्धभैरवी ऐसन्ये भगवान् शम्भुश्चैशानीश्वररूपिणा राजाज्ञा सत्प्रमाणिना मिश्रब्राह्मणवंशज सप्ताष्टानवदशैकादशपीढिस्वरूपिणः गौतमगोत्रजा सर्वे कन्याकोब्जीयशाखकः गौतमाङ्गिरजाः सर्वे प्रवरधारिणो प्रिया श्रीजगन्नाथपितुश्च परमगुरुरूपिणः श्रीहरिहरपुत्राभ्यां स्याप्येवमस्ति परं गुरुः श्रीश्यामसुन्दराग्रेण विश्वम्भरसुतवर तृतीया पुरुषा जाता सरितैककलिकदयः मधुसारथि सदाशिवाग्रजाश्च तु पुरुषः जयदाशरथि नारायणानुजाश्च वंशिनः पञ्चामपुरुषा श्रेष्ठा मधुपुत्रगणाश्च मे कैराकेशवलक्ष्मणीश्चाग्रजन्मगतिना सारथि पुत्रमार्कण्डो सदाशिवसुतादय वाहिनी प्रियगोविन्दो कृपासिन्धुश्च सोतमः विशम्भरसुते स्वग्रे जयस्य तनयद्वयम् ईशानश्रीकरो पञ्चमपुरुषाग्रजरूपिणो दाशरथिसुते कस्यास्ति माधवो प्रिय नारायणानुजामिश्रो वैष्णवत्वे बहिर्गतः षष्ठाग्रजो कैरासुतश्च हरिहरो पुनः तस्य सुताजयस्त्रियः भीमा विजयत्रिनाथः केशवामिश्रशर्मोऽयं ग्रामन्तरोगतः तथा लक्ष्मणामिश्रशर्मास्य दुहितैका समागता मार्कण्डामिश्रशर्माग्रजानुजयोश्च मध्यमः कयैरापुत्रहरिश्च पुत्रो भीमश्च दत्तकः सदाशिवाग्रवंशस्यानुजत्वेन समागतः तस्य चतस्रुपुत्रिषु भगवान् विधिविघ्नि भगवान् सूतरूपस्य जगन्नाथ सुसूतः जगन्नाथस्य पुनश्च वनमाळी तथानन्दः वनमाळे त्रयः पुत्रा शारदा लघुसहितं विघ्नेश्वरश्च कनिष्ठः शारदा पुत्रमाघि च वाहिनीमिश्रशर्मास्य कपिलपुत्रचतुरः बुधिनाथ तथा नामो श्रीहसपादसुसुताः बुधिनाथस्य चतुष्पुत्रास्ते चादुप्रकाशश्च गङ्गारामो भगीरथ्या जगन्नाथोत्तमस्तथा अनामपुत्रशिवश्च श्रीहससुतश्च रविश्रीपादसुतद्वेषु प्रमोद श्रीहरिमन्दिरे जगन्नाथसुतानन्द सदाशिवस्य गोविन्दः सन्तानं च नैव तयोश्च षष्ठपञ्चमपुरुषौ कृपासिन्धुर्भिखारी च तस्य पुत्रदण्डपाणि दण्डपाणिश्च कन्यासा मीरापुत्रो शिवव्रतः जयानुजंसरूपेणाग्रजन्मानसुतद्वयम् ईशानश्रीकरो पुत्रो ईशानपुत्रकृष्णश्च कृष्णदत्तपुत्रेण विघ्नस्वराग्रतो गतः श्रीकरपुत्ररूपेण माधवमध्यमसुतः। गोपीनाथस्य कनिष्ठो कैलाससुतदत्तक। जय श्रीकर दत्तपुत्रेण अहमत्र पालितः। जयानुज च दशराथेश्च माधव सुसुतः। वैद्यनाथश्च गोपीनाथश्च वा सुसुतस्त्रयः। वैद्यनाथसुतसार नृसिंहस्य सुसुतः। कालुचरणनाम्ना वैतस्य केदारसुसुतः। गोपीनाथस्त्रयपुत्र श्रीरामभीमसहितं कैलासधर्मतो तात ममिह जन्म जगति। श्रीरामसुतः शून्य भीमपुत्रो मनोजहि। भीमसेनस्य पुत्राश्च प्रसन्न सत्यमनुजाः। दुहितारौ च माधुर्य सनिष्ठाग्रमां कृते। नारायणश्च कनिष्ठ कैलासोऽपि पुनस्तथा। तृतीयपुरुषे कनिष्ठश्च वैष्णवरूपिणा। सप्तमपुरुषे कनिष्ठस्य पौत्र पुष्यपुत्रेण जागतः। दुर्गयाश्च प्रसादेन प्रसादितश्च सत्कुले। विघ्नेश्वराग्रपीतुश्च चत्वारो सन्ति सुसुताः। उमाकान्तश्च जय श्रीपतिगौरी च महेन्द्र। उमासुतश्च सत्यस्यात्मास्तु सद्गति सर्वथा। श्रीचन्दनेन कान्तश्च श्रीनिवासश्च वल्लभः। श्रीपतेशसुताश्चेमे गौरीपुत्रश्च सत्यव्रतः। महेन्द्रपुत्रराज श्रीमैरास दिव्यतिप्रियाः। गीता पुष्पा दुहितारो विघ्नेश्वर प्रियसुते। भगिन्यो मे प्रिये चात्र सदास्तु कुशलं तयोः। ये मृताश्च कुले ये चाद्य वैकुण्ठे चिरजीविनः। जीविताश्च कुलमध्ये जीवन्तु शरदं समाः। षट् पितॄणां च कलिकाश्च मिश्रोद्याने प्रफुल्लिताः। दशमपुरुषेषु श्रीजगन्नाथ कृपामति। राजतेऽत्र मया प्राप्य श्रीजगन्नाथ श्रीजमजग्नि तपोस्थल्यं नर्मदा दक्षिणतटे जात्राया स्मरिता कथा। नमामि श्रीजगन्नाथं नर्मदेशं बुधेश्वरं गङ्गाधरं कनिकेशं निशानेश्वरमापि च। हरि ओम्। ॐ अङ्गं हरेः पुल्लकभूषणमाश्रयन्ति भृङ्गाङ्गनेवं कुलाभरणं तमालम् अङ्गे कृताखिलविभूतिरपाङ्गलीलामङ्गल्यदास्तु मम मङ्गलदेवता। मुग्धामुहुर्विदधति वदने मुरारे प्रेम द्रवा प्रणीतानि गतागतानि। मालाधृतर्मधुकरीव महोत्पले जाषामि श्रीं सुसागरसम्भवाय। विश्वामरेन्द्रपदवी ब्रह्मदानदैक्यामानन्दहेत्रधिकं रविद्विषो। ईशानिशितमैगणामीलिता किमधिगम्यमुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रमाकेकरत्नकनीनिकपक्वनेत्रं भूतैर्मनुभुजङ्गशयनाय बाहुन्मधुसुकोशयोज हाराबलिहरिणिकामृकटायकमाला कल्याणकमलालयाय कालाम्बजालिललितोरजगैटभारे धाराधरे स्फुरतिजातडिजङ्गनेव मातु समस्तजगतं महनीयमूर्तिर्भद्राणि दिशुभार्गवनन्दनाय प्राप्तं पदं प्रथमत मङ्गल्यभाजमन्मथेन मज्जावजमन्थरमान्थरमगमनं दद्यजयानुपमस्मिन् दुष्कर्मकर्मपनेचेदाय इष्टाविशेषणजया जया दृष्टा त्रिविशलगुणं दृष्टिप्रकमरतिष्ठं कृष्णकुलममपस्मिजेबुरसुन्दरीति सा कमलसेवलवति सृष्टिफल तस्य नमः भुवनेकगुरुस्तवं सत्य नमः शुभकर्मफलप्रदनामय सत्य नमः सतपत्निकेतने पुष्टे नमः पुरुषवल्लभाय नमस्तु नालिकिनिवाय नमस्तु नमस्तु महामृगमोसनवल्लभाय सम्पर्करसम्मेलन सम्प्रदान सुहृदयकि मामे मात्र जत्र समुपासना विधिः सबकस्य सम्बन्धमानिशिस्तं हृदयं सरसिजनळ सरस धवळक्रमां सुगन्धं भवत्यार्यवलमणि त्रिभुवनभुजं दिग्धस्त्रिविकनकुममुखावसुरोजनं प्रातर्नमाजनमशैलकनाथ कमल कमलाके बलवेतं करुणाप्रदरम् अवलोकमं किञ्चन स्तुवन्ति त्रैमि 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 त्रिगुरुमन्त्रमणिगुरुवाक्य भवन्ति ते भुजभूत सुवर्णधरत्रिरण्यगुण इति सिंहशङ्कराचार्यपरिकन्नरस्तुसम्पन्नं। हरि ओं त्र्यम्बकं जदामहे सुगन्धिं पुष्टिबलं उर्वारुकमिव मुक्तं हरि ओं। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वर गुरुशाक्य परम तस्मै श्री गुरवे नमो नमः। ॐ त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव मृत्युमुखं नमो नमो बुद्धेश्वराय नमो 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 बुद्धेश्वराय नमो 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 बुद्धेश्वराय नमो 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 बुद्धेश्वराय नमो नमो नर्मदा केदारेश्वराय नमो नमो विश्वनाथ नमो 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 नर्मदा सोमेश्वराय नमो नमो नर्मदा नागेश्वराय नमो नमो नर्मदा महाकालेश्वराय नमो नर्मदा ओंकारेश्वराय नमो नर्मदा त्र्यंबकेश्वराय नमो नर्मदा भीमशंकराय नमो नर्मदा कृष्णेश्वराय नमो नर्मदा वैद्यनाथाय नमो नर्मदा मल्लिकार्जुनाय नमो नर्मदा रामेश्वराय नमो नर्मदा। ईशानेश्वराय नमो नर्मदा संडेश्वराय नमो नर्मदा ब्रह्मेश्वराय नमो नर्मदा गोकर्णेश्वराय नमो नर्मदा लोकनाथाय नमो नर्मदा लिंगराजाय नमो नर्मदा सर्व विश्वकल्याणकारकाय नमो नमः। ओम उग्रमिरमणर्वादामगनुसिंहविष्णुवरपुत्रनमामि। ओम सप्तमुखी नृसिंह सप्तमुखी महालक्ष्मी नमस्ते। हरि ओम गणानां त्वा गणपति गुं हवामहे प्रियाणां त्वा प्रियपति गुं हवामहे निधीनां त्वा निधिपति गुं हवामहे वसो माम। ओम गणनाथाय नमो नमः। ओम श्री गुरु चरण सरोज रज निज मन मुकुर सुधारि वरनो रघुवर विमल फलचारि। ओम हनुमते नमो नमः। ओम त्र्यंबकं जयामि सुगन्धिं विष्णुं सर्वारोगमे मुक्तमकमानवदुपदेशराय नमो नमः। ओम उग्रविरमणर्वातामगं नृसिंहं विष्णुपदमुतुर्नमामि। ओम नृसिंहाय नमो नमः। ओम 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 नमो भगवते वासुदेवाय नारायण नमो। ओम राम रामाय नमो राम रामाय नमो राम। ओम क्लीं कृष्णाय गोपीजनवलयाय नमो। क्लीं कृष्णाय गोपीजनवलयाय नमो। ओम भूर्भुवः स्वः सवितुर्वरेण्यं भर्गो गायत्री देवी नमो नमः। ओम गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी कुरु गंगा एतानि पुण्यतीर्थानि देवस्नानकळवन् गंगादि सप्तमातृकादिभ्यो नमो नमः। हरि ओम। ओम दुं दुर्गाय नमो दुं दुर्गाय नमो दुं दुर्गाय नमो दुं दुर्गाय नमो नमो कर्णधाराय नमो कर्णधाराय नमो कर्णधाराय नमो कर्णधाराय नमो नमः। ओम पावकान सरस्वती बाजे बाजे मजज्ञं जयसं सरस्वती नमो नमः। ओम सिंह सीताय नमः सिंह सीताय नमः सिंह सीताय नमो रंग राधाय नमो रंग राधाय नमो रंग राधाय नमो। ओम ग्रीविरमणर्वातामगं नृसिंह विष्णुपदमुतुर्नमामि। ओम सप्तमुखी नृसिंह सप्तमुखी महालक्ष्मी नृसिंह नमो नमः। ओम श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव हे नाथ नारायण वासुदेव। हरि ओम। नीलाचल निवास नित्याय परमात्मने बलभद्रनाथाय नमो नमः। ओम त्वमेव माता पिता त्वमेव त्वमेव बन्धु सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखं। श्रीलक्ष्मीनृसिंहार्पणमस्तु। सर्वेषां मङ्गलं भवतु सर्वेषां मङ्गलं भवतु। ओम श्रीलक्ष्मीनृसिंहाभ्यां नमो नमः। अद्य मम ज्येष्ठमातुः ओम जगन्नाथ प्रेतस्य दशमदिवसः अस्ति। अस्मिन् अवसरे यथा जमजातना रिक्तः भवेत् तथैव वरं देव श्रीलक्ष्मीनृसिंहाभ्यां नमो नमः। यस्मै कृतं तस्मै अर्पणम्। ओम सर्वे पितृपुरुषाः तृप्तयः सन्तु। सर्वेषां मङ्गलं भवतु सर्वेषां मङ्गलं भवतु।